कृष्णं वन्दे मन्थपाशधरं दिव्यार्भकाकृतिं शिखः वन्दत्रयोपेतं भैष्मीमध्वकरार्चितम् नारायणं निखिलपूर्णगुणैकदेहं निर्दोषम् आप्यतमम् अपि अखिलैः सुवाक्यैः अस्योद्भवादिदम् अशेषविशेषतोऽपि वन्द्यं सदा प्रियतमं मम तन्नमामि। अस्मिन् भाष्ये आरम्भे सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्त्यं हेतुमदेवशं नमस्यामः। सूत्रांशुभिः तमांसि विदाय वस्तूनि यः परीक्षयते स जयति सात्यवतेयो हरिः अनुवृत्तः नतः प्रेष्ठः इति मङ्गलाचरणम्। पद्मावती अत्र सूत्रांशुभिः तमांसि विदस्य वस्तूनि यः परीक्षयते इति लिखितम्। व्यासः एव सूर्यः। व्यासाख्य सूर्यः ब्रह्मसूत्राणि रचयामास। सूर्यस्य किरणाः ब्रह्मसूत्राणि एव। तैः किरणैः अंधकारं निरस्य वस्तूनि प्रकाशयति इति वर्तते। परन्तु अत्र अत्यन्तं सूक्ष्मरूपेण यः परीक्षयते इति लिखितम्। परीक्षयते इति श्रुत्वा अस्माकम् आपाततः किं ज्ञायते? क्षयं करोति, नाशं करोति इति उपलभ्येत। वस्तूनि यः परीक्षयते, परन्तु तथा न ईक्षणं ईक्षयते, सः प्रकाशयति इति कृत्वा तथा लिखितं परीक्षयते इति। यदि परीक्षयति इति लिख्यते तर्हि परीक्षयति इति यदि भवति तर्हि नाशः इत्यर्थः भवति। परीक्षयते अतः सर्वत्र प्रकाशयति इत्यर्थः उपलभ्यते। अनन्तरं पिबन्ति ये भागवतम् आत्मनः सताम् इत्यादि न च भक्तिरपि कर्मैव इति वाच्यं तदपि उक्तम्। योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदित्सया ज्ञानं कर्म च भक्तिश्च न उपायः अन्यः इहास्ति कर्हिचित् इति भवेत्। तत्र त्रिदिदं वर्तते। अन्यो हस्ति इति वर्तते, तथा न अन्यः इह अस्ति। उपायः अन्यः इह कर्हिचित् नास्ति इति तत्र अन्वयः। इत्यादि स्मरणात् केचिन् नित्यानित्यवस्तु विवेकात् ज्ञानान्तर्यं तदर्थं भाषन्ते तन्निरासायाः न च इति नित्य इति चतुष्टये इति। नित्यानित्य विवेकादि साधन चतुष्टय संपत्त्यानन्तर्यं शक्तं वक्तुं न शक्यं वक्तुम् इति खण्डितम्। कुतः? चतुष्टये इत्यस्य अर्थः कः? नित्यानित्य वस्तु विवेकः, इहामत्र फलभोग विरागः, शमादि षट् संपत्, मुमुक्षुत्वम् इति साधन चतुष्टयत्वम्। एतदनन्तरं ब्रह्मजिज्ञासा करणीया इति शङ्करभाष्ये उक्तम्। तस्याः साधनचतुष्टय सम्पत्तेः तत् अत्र सम्यक् लिखितं। तत्त्वज्ञ सत्प्रसंगात् पूर्वं दुर्लभत्वात् इति लिखितम्। एतत् कदा लभ्यते? नित्यानित्य विवेकः, इहामुत्र फलभोग विरागः। इहामुत्र फलभोग विरागः नाम अस्मिन् लोके यानि फलानि प्रयोजनानि उपलभ्यन्ते तेषु फलेषु प्रयोजनेषु वैराग्यं। तथैव स्वर्गादि यत् फलं न दृश्यते इदानीम् अस्माकम् अन्यलोके वर्तते, स्वर्गलोके यत् फलं भवति तदपि फलम् अनित्यफलम् इति तत्रापि विरागः भवेत्, वैराग्यं प्राप्नुयात्।
अनन्तरमेव ब्रह्मसूत्रस्य अध्ययने अस्माकं प्रवृत्तिः भवति इति अत्र उच्यते। एतत् सर्वम् इदानीम् एतत् सर्वं कदा भवति इति अत्र विचिन्त्यते। एतत् सर्वं यदि तत्त्वज्ञः गुरुः उपलभ्यते तदानीमेव अस्माकं नित्यं वस्तु किम् अनित्यवस्तु किं तस्य फलं किं भवति कुत्र विरागः करणीयः इत्यादिकं सर्वं कदा ज्ञायते अस्माकं यदा तत्त्वज्ञ सज्जनः सत्प्रसङ्गः यः तत्त्वज्ञः सत्त्वज्ञाख्यः सज्जनः यदि अस्माकम् उपलभ्य तस्मिन् स्नेहं विधाय तत्र यदि पाठादिकं श्रूयते तदानीं शास्त्रज्ञानं सञ्जायते। अनन्तरमेव जगति इदं वस्तु नित्यम् इदम् अनित्यम् इति नित्यानित्यवस्तु विवेकः ज्ञानम् अस्माकं भवति। इहामुत्र फला भोग विरागोपि तदैव भवति शास्त्रज्ञान अनन्तरमेव। अतः तत्पूर्वं दुर्लभत्वात् एतद् न कथनीयम् साधनचतुष्टय अनन्तरम् इति न कथनीयम् इति उच्यते। सत्प्रसङ्गे तदेव उच्यते सत्प्रसङ्गेन शिक्षायां सत्यां ततः परस्मिन् काले सा सम्पत्तिर्भवितुं युक्ता। सत्प्रसङ्गेन सज्जनानां प्रसङ्गेन तत्र तत्रैव आगच्छति वा सज्जनानां प्रसङ्गेन तदेव उच्यते सत्प्रसङ्गेन शिक्षायां सत्यां ततः परस्मिन् काले सा सम्पत्तिर्भवितुम् अर्हति। यदा सज्जनसकाशं गत्वा तत्त्वज्ञस्य सकाशं गत्वा विद्यां प्राप्नुमः तदनन्तरमेव अस्माकं सा सम्पत्तिः भवति। का सम्पत्तिः नित्यानित्यवस्तुविवेकः इहामुत्र फलभोगविरागः मुमुक्षुत्वं शमदमादिसाधनसम्पत् इत्यादिकम् अनन्तरमेव उपलभ्यते। शिक्षा इति वर्तते। अनन्तरम् एतदुक्तं तदवाप्तज्ञानाः खलु देशिकभावानुसारिणः सनिष्ठादिभेदात् त्रिधा भवन्ति। तदवाप्तज्ञानाः खलु देशिकभावानुसारिणः तदेव उच्यते। तदवाप्ताः अवाप्तज्ञानाः खलु सज्जनोपदेशेन यदि ज्ञानम् उपलभ्यते अनन्तरमेव देशिकभावानुसारिणः देशिकः नाम कः आचार्यः आचार्यस्य भावम् अभिप्रायम् अनुसरन्ति अनन्तरमेव अनुसारिणः सनिष्ठादिभेदेन भेदात् त्रिधा ते भवन्ति इति उच्यते। अतः तदानीमेव तेषां निष्ठापूर्वकं कर्म कुर्वन्ति इति तत्र त्रिधा भवन्ति इति उक्तम्। भाष्ये तदवाप्तज्ञानः खलु देशिकभावानुसारिणः सनिष्ठादिभेदात् त्रिधा भवन्ति इति उक्तम्। सनिष्ठादिभेदात् त्रिधा भवन्ति इति आचार्य उपदेशानन्तरम् अपि त्रिविधजनाः उपलभ्यन्ते अस्माकं। तदेव उच्यते। केचन भवन्ति तत्र निष्ठापूर्वकं कर्म कुर्वन्ति
ते सनिष्ठाः श्रद्धापूर्वकम् आचार्यस्य भावं स्वीकृत्य श्रद्धापूर्वकं कर्म कुर्वन्ति ते सनिष्ठाः अनन्तरं निष्ठा पूर्वमेव वर्तते परन्तु लोकसङ्ग्रहार्थं केचन कार्यं कुर्वन्ति ते पुनः परिनिष्ठिताः इति उच्यन्ते अनन्तरं केवलं निरपेक्षः यत्किमपि नैव अपेक्षन्ते ध्यानकरणे ध्यानं सम्पादयितुं ते इच्छन्ति ते पुनः निरपेक्षाः इति उच्यन्ते तादृशाः भवन्ति आचार्यस्य उपदेशानन्तरं केवलं ध्यानार्थं ते अत्र आगमिष्यन्ति निरपेक्षाः शिष्यमपि नैव सम्पादयन्ति यत्किमपि न ते केवलं ध्याने निरताः भवन्ति ते तु निरपेक्षाः इति उच्यन्ते अनन्तरं भाष्ये किमुक्तं निष्ठया तदेव उक्तं निष्ठया कर्माणि आचरन्तः सनिष्ठाः लोकसञ्जिगृक्षया तानि आचरन्तः परिनिष्ठिताः मूले भाष्ये वर्तते अतः अहम् एवं निक्षिप्तवान् अत्र एतदपि आवश्यकं तदपि आवश्यकम् इति अनन्तरं परिनिष्ठिताः ध्यानमेव अनुतिष्ठन्तः निरपेक्षाश्च सर्वे ह्येते ब्रह्मविद्यैव स्वभावानुसारे परं ब्रह्म गच्छन्ति इति उपरि उपरि विशदी भविष्यति एतत् सर्वं सर्वे ह्येते एते सनिष्ठाः परिनिष्ठिताः निरपेक्षाः इति त्रिविधाः ये जनाः वर्तन्ते भक्ताः ते सर्वेपि ब्रह्मविद्यां प्राप्य तत्तत् स्वभावानुसारेण परं ब्रह्म गच्छन्ति अर्थात् तत्तत् स्वभावानुसारि परं ब्रह्म गच्छन्ति इति उक्तम् अतः तत्तत् स्वभावानुसारि तैः यावत् तैः साधनादिकम् अनुष्ठितं भवति तावद्रूपेण ब्रह्म अर्थात् विष्णुलोकं प्राप्नुवन्ति तत्र सुखमपि तथैव प्राप्नुवन्ति अतः मोक्षेपि तेषां सुखे साम्यादिकं नास्ति मोक्षेपि सुखे वैलक्षण्यं भवति एकरूपेण मोक्षः एकरूपेणैव भवति सर्वेषाम् इति नास्ति सर्वे परे व्यये सर्व एकी भवन्ति इति श्रुतिर्वर्तते परे व्यये सर्व एकी भवन्ति इति निरञ्जनः परमं साम्यमुपैति इति श्रुतिरपि वर्तते परन्तु निरञ्जनः सन् परमं साम्यम् उपैति ब्रह्मस्वरूपं न गच्छति इत्यर्थः परमसाम्यत्वं नाम किम् अत्र यथा किञ्चित् साम्यत्वं जीवस्य भगवतः वर्तते इदानीं नित्यत्वं वर्तते ज्ञानत्वं वर्तते परन्तु दुःखी वर्तते अत्र जीवः परमात्मा तु निर्दुःखः परन्तु मोक्षे परमसाम्यत्वं नाम किं संसारापेक्षया किञ्चित् साम्यत्वम् अधिकं मोक्षे जीवस्य भवति किञ्चित् किम् अधिकं किं भवति तत्र इदानीम् अस्माकं ज्ञानं वर्तते पूर्णज्ञानं नास्ति अस्माकं जीवस्वरूपे यत् पूर्णज्ञानं वर्तते तत्पूर्णज्ञानम् इदानीं संसारे न प्रकटितं परन्तु मोक्षप्राप्त्यनन्तरं जीवस्य स्वभावे यत् पूर्णं ज्ञानं वर्तते तत् प्रकटितं भवति अनन्तरम् अत्र दुःखं वर्तते परन्तु मोक्षे निर्दुःखत्वं भवति परमसाम्यं नाम भगवता किं साम्यं नाम भगवान् निर्दुःखः वयं दुःखिनः संसारे इदानीम् अथापि भगवत्साम्यम् अस्माकं वर्तते किञ्चित् साम्यं वर्तते कथं भगवान् नित्यः चैतन्यरूपेण भगवान् नित्यः तद्वदेव वयमपि इदानीं चैतन्यरूपेण वयमपि नित्याः एवं रूपेण किञ्चित् साम्यं वर्तते
निरञ्जनः परमं साम्यम् उपैति इति श्रुतिर्वर्तते। परमसाम्यत्वं नाम श्रीभाष्ये किमुच्यते? परमसाम्यत्वं नाम यावदानन्दादिकं ब्रह्मणः वर्तते तथैव अयमपि जीवः भगवतः समानतां गच्छति। यतः इयं श्रुतिः वदति निरञ्जनः परमं साम्यम् उपैति, परमं साम्यम् उपैति इति उक्तम्। परमसाम्यत्वं नाम आनन्दादिष्वपि तत्साम्यत्वं भवति इति उच्यते। पूर्णरूपेण स्पष्टतया न कथयन्ति, उच्यते, परन्तु तथा न भवति। परमसाम्यत्वं नाम किं? निर्दुःखत्वं तत्र भवति। जीवस्वरूपे यश्च पूर्णानन्दः इदानीमपि वर्तते, परम् अज्ञाने आवृतं वर्तते। मोक्षप्राप्त्यनन्तरम् अज्ञानं पूर्णरूपेण निवृत्तं भवति, तत्र अज्ञानं न भवति। अतः जीवस्वरूपे यत् परिज्ञानं वर्तते तत् पूर्णरूपेण प्रकटितं भवति, निर्दुःखत्वं भवति। अनन्तरं मोक्षे पुनः यं यं सुखी कामयतेऽत्रमत्र संकल्पमात्रात् सकलोऽपि सस्यात् इति वर्तते। तत्र पुनः मुक्तः यत् मनसि सः संकल्पं करोति झटिति सत्यकामः भवति। तदानीं भवति सत्यसङ्कल्पः भवति। सत्यसङ्कल्पः नाम एतादृशसङ्कल्पवान् भवति। यत् तन्मनसि भवति झटिति सर्वमपि उपलभ्यते तदानीम्। इदानीम् उपलभ्यते वा? नास्ति। अतः भगवान् तथैव करोति किल, तद्वदेव तत्तद्योग्यतानुसारेण सत्यसङ्कल्पत्वादिकमपि तत्र भवति। तस्य सङ्कल्पः सत्यं भवति, निजं, परन्तु कियत्पर्यन्तं तस्य सङ्कल्पः हे अहं ब्रह्माण्डं सृजामि इति यदि सङ्कल्पं करोति तत् सत्यं न भवति। अतः अत्र भाष्ये सूक्ष्मरूपेण उक्तम्, अत्र विद्याभूषणैः समीचीनम् उक्तं। किमुच्यते अत्र भाष्ये? स्वभावानुसारि परं ब्रह्म गच्छन्ति। तत्तत् स्वभावानुसारि परं ब्रह्म गच्छन्ति ते। तत्तत् स्वभावे यादृशज्ञानम् आनन्दं वा वर्तते तादृशं परं ब्रह्म गत्वा तादृश आनन्दवान् भवति। भगवती यद् यो आनन्दः वर्तते तथा आनन्दः वा अन्येषु जीवेषु ब्रह्मादयः सन्ति, इदानीं ब्रह्मादयः सन्ति, तेषां यः आनन्दः वर्तते सः आनन्दः अस्माकं न लभ्यते। इदानीं यदि लोके साधनकर्तारः बहवः वर्तन्ते, ब्रह्मापि साधनं करोति, शिवोपि साधनं करोति, चैतन्यप्रभुरपि साधनं करोति, प्रभुना पादौपि साधनं करोति, वयमपि साधनं कुर्मः। एवं चेत् यदि अस्माकं समेषां मोक्षः यदि भवति तर्हि अत्र अत्यधिकसाधनम् अस्माभिः कृतं वा? नैव कृतम्। अतः ब्रह्म वर्तते, ब्रह्मणः यः आनन्दः वर्तते स एव आनन्दः कथं वा मम भवेत्? अत्रे साधनतारतम्यं वर्तते। अतः मोक्षेपि आनन्दे तारतम्यम् अवश्यं भवेदेव, तदेव उच्यते। एतत् सर्वम् उपरि उपरि विशदीभवन्ति, उत्तरत्र सूत्रेषु एतत् सर्वं विशदीक्रियते। अनन्तरं नन् ओङ्कारश्चादशब्दश्च द्वावेतो ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तेन माङ्गलिकौ उभौ इति स्मृतिः वर्तते। ओङ्कारश्च अथ शब्दश्च, ॐ अथ इति द्वौ शब्दौ, ओङ्कारश्चाद शब्दश्च द्वावेतो ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मान् माङ्गलिकौ उभौ इति स्मृतेः। मङ्गलमेव अथ शब्दार्थः। अतः अथ इत्यस्य मङ्गलम् इत्येव अर्थः, अनन्तरम् इति नार्थः इति वदन्ति। मङ्गलमेव अर्थः। शास्त्रारम्भैः शिष्टाः विघ्ननाशाय तदाचरन्ति इति चेन्मैवम्। शास्त्रारम्भे शिष्टाः किं कुर्वन्ति?
विघ्नस्य नाशनार्थं तदाचरन्ति अथ शब्दस्य प्रयोगं कुर्वन्ति मङ्गलं किल अथ शब्दः ॐ इति वदन्ति अथ इति वदन्ति कुतः विघ्नविघातार्थं इति अथ शब्दस्य आनन्तर्यवचनार्थः न किन्तु अथ इति माङ्गलिकशब्दः अथ इत्यस्य अर्थः मङ्गलम् इत्येव इति यदि वदन्ति तर्हि तद् न समीचीनम् इति उच्यते। तदुच्यते मयम् ईश्वरस्य विघ्नाशङ्का विरहात्। इदानीं वेदव्यासः ब्रह्मसूत्रं करोति, वेदव्यासस्य विघ्नशङ्का एव नास्ति, अतः विघ्नशङ्कया कथं वा अथशब्दं सः प्रयुङ्क्ते नैव सः अथशब्दं प्रयुञ्जीत, अतः अथ इत्यस्य मङ्गलम् इति अर्थः न भवेत्। नैव भोः वेदव्यासः कश्चन ऋषिः किल, नैव भगवान् सः, अतः विघ्नाः भवन्ति किल, विघ्नपरिहारार्थम् अथ इति उक्तम् इति यदि उच्यते तर्हि नैव वेदव्यासः साक्षात् ईश्वर एव इति उच्यते। कुत्र उक्तं तस्य ईश्वरत्वं? कृष्णद्वैपायनं व्यासं विद्धि नारायणं प्रभुम् इति सम्यक् उक्तं वर्तते। विष्णुपुराणे तत्र समीचीनं वर्तते। विष्णुपुराणे किमुच्यते? पराशरवाक्यं मैत्रीं प्रति स्वतः तस्य पिता पराशरः वर्तते किल, स एव वदति अहं कश्चन ऋषिः, मत्पुत्रः व्यासः वर्तते किल, स तु साक्षात् विष्णुः भगवान् इति स एव वदति। यः स्वकीयं पुत्रमेव वदति, स्वकीयस्य विष्णुत्वं न वदति, सः स्वपुत्रस्य अयमेव विष्णुः इति व्यासं कृष्णद्वैपायनं व्यासं विद्धि नारायणं प्रभुम् इति स्वतः एव मैत्रीं प्रति वदति सः। तथापि मङ्गलात्मकत्वात् तस्मात् कम्बुस्वनादिवत् तत् सम्भवेत् इति तेनैव लोकोऽपि सङ्गृहीतः। तस्मात् तादृशस्य पुंसः तदनन्तरं तज्जिज्ञासा युक्ता। तथापि एवं वदन्ति भवतु नाम विष्णुः भवतु नाम, अतः तस्य विघ्नाः न सन्ति, अतः विघ्नविनाशनार्थम् अथ शब्दस्य मङ्गलार्थत्वं न भवेन्नाम। परन्तु अन्यदपि तत्र उच्यते। अनन्तरं कोह्यन्नः पुण्डरीकाक्षान् महाभारतकृत् भवेत् इत्यपि वाक्यशेषः अस्माभिः स्वीकरणीयः। टीकायाम् उच्यते न केवलं तदेव वाक्यं कोह्यन्यः पुण्डरीकाक्षात् कृष्णं द्वैपायनं कृष्णद्वैपायनं व्यासं विद्धिनारायणं प्रभुम् इत्येतावदेव न, किन्तु कोह्यन्यः पुण्डरीकाक्षात् महाभारतकृत् भवेत् इति तत्रैव वर्तते। एवं तत्रैव कोह्यन्यः पुण्डरीकाक्षात् महाभारतकृत् भवेत् इति वाक्यशेषः इति वर्तते। अधोभागतः पञ्चमवाक्यम्। तथापि मङ्गलात्मकत्वात् तस्मात् अथशब्दः मङ्गलात्मको वा न वा इति चेत् मङ्गलात्मकत्वं वर्तते। ओङ्कारश्च अथशब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मान् माङ्गलिकौ उभौ इति उक्तम्। अतः माङ्गलिकत्वं वर्तते वा न वा? माङ्गलिकत्वं वर्तते, अथशब्दस्य माङ्गलिकत्वं वर्तते अन्यत्र। अतः कम्बुस्वनादिवत् कम्बुस्वनः वर्तते, शङ्खध्वनिः वर्तते। शङ्खध्वनेः मङ्गलात्मकत्वम् अस्ति। तद्वदेव अथशब्दस्यापि अथ इति यदि उच्यते
मङ्गलम् इत्यर्थः। शङ्खध्वनिः क्रियते कुतः मङ्गलात्मकत्वात्। तद्वदेव कम्बुस्वनादिवत् तत्सम्भवेत्। अतः अथशब्दस्यापि मङ्गलात्मकत्वम् अङ्गीकार्यं। तेनैव लोकोऽपि सङ्गृहीतः इति। तस्मात् अथशब्दात् तत् मङ्गलं तादृशस्य निष्कामकर्मादिविशुद्धस्य पुंसः तत्सङ्गृहीतः, लोकोऽपि सङ्गृहीतः। अर्थात् किं लोकोऽपि तेनैव लोकोऽपि सङ्गृहीतः इत्यस्य अर्थः कः? एवम् अर्थस्य कथनेन मङ्गलसूचनेन लोकसङ्ग्रहरूप उपदेशः अत्र लिखितो वर्तते। किमिति? ग्रन्थादौ माङ्गलिकशब्दप्रयोक्तव्यः इति। नैव तस्य विघ्नः यद्यपि नास्ति, स तु व्यासः। एवं चेत् अथशब्दस्य मङ्गलार्थत्वं कुतः, मङ्गलत्वं कुतः इति चेत् नैव लोकसङ्ग्रहार्थम्। अन्ये जनाः अथ इति आरम्भे वक्तव्यं। कुतः? माङ्गलिकः सः शब्दः। तत्प्रयोगेन किं भवति? अस्माकं पुनः विघ्नाः भवन्त्येव, तेषां विघ्नानां नाशः भवति। भगवतः विघ्नाः न सन्ति, अतः तेन कुतो वा प्रयुक्तः इति चेत् लोकसङ्ग्रहार्थं। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः, स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते इति लोकसङ्ग्रहार्थं भवेन्नाम इति चेत् लोकसङ्गृहीता। तस्मात् तादृशस्य पुंसः इत्यस्य अर्थः कः इति चेत् तादृशस्य निष्कामकर्मादिविशुद्धस्य पुंसः तदनन्तरं निष्कामकामादिविशुद्धः पुरुषः तदनन्तरं जिज्ञासा युक्ता। तदनन्तरं नाम किं? सत्संग तत्त्ववित् सत्प्रसंगानन्तरम् इत्यर्थः। तत्त्ववित् सत्प्रसंगानन्तरं जिज्ञासा युक्ता इति सूत्रार्थः भवति। अंकौ वृत्तिपरौ यौ तौ भाषौ भाष्यकृताधृतौ तौ एव सूक्ष्मे लिखितौ द्वयोः क्रमजिगृक्षया। अत्र नास्ति, मूले नास्ति, परन्तु व्याख्याने टीकायाम् एतदुक्तम्। भाष्ये किमपि वर्तते। अबिन्दुमस्तकः यः अङ्कः सूत्रतो वृत्तितोऽपि सः द्विबिन्दुमस्तकस्त्वेषः बोध्यो अधिकरण आश्रितः इति पुनः किञ्चित् लिखितं तत्र भाष्ये लिखितं। भाष्ये किं लिखितं? तदनन्तरं जिज्ञासायुक्ता इति एतावत् सर्वं लिखितम्। अनन्तरम् अयं विशेषांशः लिखितः। सूत्रं वर्तते। सूत्रे तथा वृत्तौ बिन्दुमस्तक बिन्दुः शिरसि भवेत्। यत्र अङ्कः न भवति, परन्तु अधिकरणे तत्सर्वं तदेव उच्यते। अबिन्दुमस्तको योऽङ्कः सूत्रतो वृत्तितोऽपि सः द्विबिन्दुमस्तकस्त्वेषः बोध्यः अधिकरणाश्रितः। अधिकरणे पुनः द्विबिन्दुयुक्तः तत् भवति इति अत्र लिखितम्। तस्य पूर्णार्थः कः इति अत्र लिख्यते। अंकौ वृत्तिपरौ यौ तौ भाषौ भाष्यकृताधृतौ तावेव सूक्ष्मे लिखितौ द्वयोः क्रमजिगृक्षया। पूर्वाधिकरणे तादृशस्य पुंसः ब्रह्मज्ञाने इच्छा युक्ता इत्युक्तः।
ब्रह्मसुखं तु परेश इति हा अत्र अत्र अन्ते वर्तते अन्ते वर्तते तदेव तत्र किं वर्तते इति तत्र किम् उच्यते नाम अङ्कौ वृत्तिपरौ यौ तौ भाष्ये तत् भाषौ न भाषौ इति न शब्दः नास्ति भाष्ये भाष्यकृता धृतौ तावेव सूक्ष्मे लिखितौ द्वयोः क्रमजिगृक्षया इति श्लोकः वर्तते तस्य अर्थः कः अङ्कौ वृत्तिपरौ यौ तौ भाष्ये अथ शब्दस्य अनन्तर इति अर्थे तथैव अतः इति शब्दस्य हेतुः इत्यर्थे वृत्तिग्रन्थे भाष्यकारः भाष्यग्रन्थे तथैव वर्णितवान् अतः उभयपरिच्छेदेषु क्रमशः क्रमरूपेण सूक्ष्मरूप अर्थः तत्र अभिव्यक्तो वर्तते अत्र किञ्चित् अन्यत् लिखितम् अत्र किञ्चित् अन्यत् लिखितम् हरि ओम् अभूत् वा उपलब्धं वा
उपलब्धं वा? हा। अर्थात् किमुच्यते अत्र अथ इत्यस्य अनन्तरम् इत्यर्थः वर्तते। एवम् अतः इत्यस्य हेतुः इत्यर्थः वर्तते। एतदेव परिच्छेदद्वयम् इति उच्यते। एतद् अर्थद्वयम्। एतद् अङ्कौ वृत्तिपरौ यौतौ भाष्ये एतादृश रूपवृत्तिग्रन्थेषु पुनः भाष्यकारः भाष्यग्रन्थे एवं रूपेण अतशब्दस्य अनन्तरम् इति अर्थे अतः इत्यस्य हेतोः इत्यर्थे तत्र भाष्यकारः भाष्यग्रन्थे उक्तवान्। तौ भाष्ये अङ्कौ वृत्तिपरौ यौतौ भाष्ये इत्यस्य तदेव अर्थः। परन्तु क्रमशः तस्य अर्थः करणीयः इति सूक्ष्मरूपेण अत्र अभिव्यक्तो भवति इति उच्यते। सूक्ष्मरूपेण अत्र लिखितम् अङ्कौ वृत्तिपरौ यौतौ भाष्ये इति भाषौ इति न भाष्ये भाष्यकृतादृतौ तव्येव सूक्ष्मे लिखितौ द्वयोः क्रमजिगृक्षया तदेव उच्यते। अर्थात् सूक्ष्मरूपेण भाष्ये एव भाष्ये पुनः तद् लिखितं वर्तते। अथशब्दस्य अनन्तरार्थः अथशब्दस्य हेतुः इत्यर्थः इति स्फुटतया तत्रैव लिखितं वर्तते। वृत्तिग्रन्थे पुनः सूक्ष्मरूपेण तस्य विषयस्य प्रस्तावः कृतः। तदेव उक्तम् अबिन्दुमस्तको योऽङ्कः सूत्रतो वृत्तितोऽपि सः द्विबिन्दुमस्तकस्त्येव बोध्यः अधिकरणाश्रितः इति तदुक्तम्। अनन्तरं किमुच्यते? तस्मात् तादृशस्य नाम यः ब्रह्मज्ञानेच्छा यस्य पुनः निष्कामकर्मादिविशुद्धस्य पुंसः तादृशस्य किं भवति? तदनन्तरं ब्रह्मजिज्ञासा युक्ता इति उक्तम्। तदनन्तरं ब्रह्मजिज्ञासा युक्ता इति उक्तं। तदनन्तरं नाम किं? कर्मानन्तरम् इति न। निष्कामादिकर्म विशुद्धस्य पुंसः तदनन्तरं सत्सङ्गोत्तरं तरम् इत्येव अर्थः। ब्रह्मजिज्ञासा युक्त इति एतत् सर्वं प्रथमाधिकरणे उक्तम्। इदानीं द्वितीयाधिकरणस्य पीठिका दीयते। जन्माद्यस्य यतः इति द्वितीयमधिकरणं तस्य पीठिका दीयते। ननु पूर्वत्र भूमशब्देन च जीवम् अभ्युपेत्य ब्रह्मशब्देनापि तमेव आह प्राक् प्राणप्रक्रिया पतिजायादिप्रीतिसंसूचनया च तस्यैव प्रत्ययत्वात् बृहज्जातिजीवकमलासनशब्दराशिषु इति ब्रह्मशब्दस्य च तत्र रूढिः इत्येतां भ्रान्तिम् अपनेतुम् आरम्भः इति उच्यते। इदानीं किम् उच्यते? प्रथमतः किम् उक्तं? भूमशब्दः यो वै भूमा तत्सुखम् इति उक्तं। तथा आत्मशब्दः वर्तते तत्र। अथातो ब्रह्मजिज्ञासा ओम् इत्यत्र आत्मानमेव अवेदीत् इत्यादिकमपि तत्र आत्मशब्दस्य प्रयोगः कृतः। तत्र किं भूमशब्देन तथा आत्मशब्देन च जीवः एव तत्रापि उक्तः वर्तते।
जीवः तथैव यथा भूमशब्देन जीवः उच्यते तथैव आत्मशब्देनापि जीवः यथा उच्यते तथैव अथातो ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रे ब्रह्मशब्देन जीवः एव अत्र कथितः वर्तते। अतः अथातो ब्रह्मजिज्ञासा इति शब्देन विष्णोः जिज्ञासा इति नार्थः जीवस्य जिज्ञासा इत्येव अर्थः वक्तव्यः। भवद्भिः किम् उक्तं यो वै भूमा तत्सुखम् आत्मा इत्येव उपासीत इत्यादिकम् उक्तं। तत्र आत्मा इति शब्दस्यापि जीवः अर्थः इति वर्तते, भूमा इति शब्दस्यापि जीवः इत्यर्थः वर्तते। एवञ्च विषयवाक्ये भूमा शब्दप्रयोगेन अथवा आत्मा इत्येव उपासीत इत्यत्र आत्मशब्दप्रयोगेन च विष्णोः जिज्ञासा करणीया इति अर्थः न भवति। अथातो ब्रह्मजिज्ञासा ओम् इति वर्तते। अत्रापि ब्रह्मशब्दः वर्तते, ब्रह्मशब्दस्यापि जीवः इत्येव अर्थः। अत्र किम् अत्र किम् अतः अत्र भूमशब्देन जीवः एव संगतः, आत्मशब्देनापि जीवः एव संगतः। अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्देनापि जीवः एव उक्तः वर्तते। अतः तत् कथं संसूचनया तस्यैव प्रत्ययत्वात् प्राक् प्राणप्रक्रिया परिजायादि प्रीति संसूचनया तत्र उच्यते पूर्वं किमासीत् इति उच्यते। अत्र किम् अत्र अभूत्, तत्र किमपि न लिखितं पुनः। उत्तरत्र वर्तते 54 पेज् मध्ये। अत्र वर्तते वा 50? अत्र 54 वर्तते, तत्र 56 पेज् भवति, अत्र 54 भवति। अत्र वर्तते। नानु पूर्वत्र भूमशब्देन जीवमुपेत्य ब्रह्मशब्देनापि तमेव आह। यतः प्राक् प्राणप्रक्रिया पतिजायादि प्रीति संसूचनया च तस्यैव प्रत्ययत्वात् इति उच्यते। तत्र किम् अभूत्, भूमशब्दस्य तात्पर्यं जीवः इत्येव। ब्रह्मजिज्ञासा इति सूत्रेपि ब्रह्मशब्दस्य प्रयोगः जीव एव वर्तते। यतः भूममोदकवाक्ये यो वै भूमा तत्सुखम् इति छान्दोग्योपनिषदि किमुच्यते, प्राणप्रक्रियायाः वर्णनं क्रियते। एवम् आत्मा वा एषः एवमुक्त्वा पति पुत्रादि प्रीतीनाम् उल्लेखः तत्र वर्तते। अतः एतेषु स्थलेषु आत्मशब्दस्य ब्रह्मशब्दस्य भूमशब्दस्य च जीवस्यैव उल्लेखः बोधः अस्माकं भवति। एवम् अथातो ब्रह्मजिज्ञासा इति स्पष्टम् उक्तं किल, ब्रह्म इति शब्दः वर्तते इति चेत् अभिधाने कोशे बृहज्जातिजीवकमलासन शब्दराशिषु इति वर्तते। ब्रह्मशब्दस्य प्रयोगः कुत्र वर्तते, बृहत् ब्रह्मा, अनन्तगुणवान् ब्रह्मा विष्णुः
इत्यस्मिन्नर्थेपि ब्रह्मशब्दः वर्तते बृहत् ब्रह्म अनन्तरं जाति ब्राह्मणजातिः इत्यत्रापि ब्रह्मशब्दप्रयोगः वर्तते बृहजाति जीवः इत्यस्मिन् अर्थे वर्तते कमलासनः चतुर्मुखब्रह्मा इत्यर्थेपि ब्रह्मशब्दप्रयोगः वर्तते अनन्तरं आम्रकोशे वर्तते कमलासन शब्दराशिषु इत्यस्य वेदे वेदेपि ब्रह्मशब्दप्रयोगः भवति ब्रह्मविद् ब्रह्मैव भवति इति वेदेपि उक्तं ब्रह्मविद् ब्रह्मैव भवति इत्यस्य अर्थः कः यः ब्रह्मवित् अर्थात वेदादिकं सम्यक् जानाति सः ब्रह्मैव भवति पूर्णज्ञानवान् भवति इत्यर्थः तत्र तद्वदेव बृहज्जातिजीवकमलासनशब्दराशि तदनुसारेण ब्रह्मशब्दस्य बहवः अर्थाः वर्तन्ते अतः निर्वच्छिन्न परमात्मा ब्राह्मणजातिः जीवात्मा पद्मयोनिः अर्थात् चतुर्मुखः एवं ब्रह्मा इत्यस्य शब्दराशिः वेदः इत्येषु अर्थेषु रूढिरेव वर्तते अतः ब्रह्मशब्दस्य जीवः इत्यर्थस्वीकारे कः दोषः इति प्रश्नः क्रियते ब्रह्मशब्दस्य तत्र रूढिरेव इत्येतां भ्रान्तिम् अपनेतुम् आरम्भः एवं भ्रान्तिः केषाञ्चित् स्यात् तां भ्रान्तिं निरासयितुम् इदानीम् उच्यते तैत्तरीयके भृगुर्वैवारुणिः वरुणं पितरमुपततार अदीहि भगवो ब्रह्मेति इति तत्र पूर्णरूपेण उपक्रमः वर्तते भृगुर्वैवारुणिः वरुणं पितरमुपततार भृगुः वारुणिः वरुणस्य पुत्रः अयं भृगुः वरुणं प्रति गतवान् पितरं वरुणम् उपसतार किमिति अदीहि भगवो ब्रह्मेति इति वर्तते ब्रह्मणस्वरूपं मां प्रति बोधयतु ब्रह्मविद्यायाः उपदेशं करोतु इत्येव सः प्रारम्भं कृतवान् उपक्रमः तत्र वर्तते अतः तदानीं वरुणः किं वदति यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिदं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति इति उक्तवान् वरुणः किमुक्तवान् यतो वा इमानि भूतानि जायन्ति येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति मध्वाचार्यैः अभिसंविशन्ति इति शब्दः सम्यक् स्वीकृतः यतः शङ्करभाष्ये किमुच्यते एतदेव उक्त्वा यतो वा इमानि भूतानि जायन्ते इति उत्पत्तिः येन जातानि जीवन्ति इति स्थितिः यत् प्रयन्ति इति लयः उक्तम् अतः जन्माद्यस्य यतः इति सूत्रस्य उत्पत्तिस्थिति लयकर्ता ब्रह्म इत्येव उच्यते इति परन्तु माध्वभाष्ये किमुच्यते अत्र भाष्ये सृष्ट्यादि अट्टकर्तृत्वम् इति उच्यते सृष्टिः स्थितिः नियमनं ज्ञानम् अज्ञानं बन्धः मोक्षः इति सृष्टिस्थितिश्च संहारौ नियति ज्ञानमावृतिः बन्धमोक्षावपि स्यासु श्रुतिसूक्ता हरेः सदा इति अट्टकर्तृत्वं सृष्टिस्थिति लय नियमन ज्ञान अज्ञान बन्ध मोक्ष इति अट्टकर्तृत्वं वक्तव्यं मोक्षदाता कः एवं चेत् सृष्टिं करोति लय नियमनं ज्ञान अज्ञान बन्ध मोक्ष इति अष्टकर्तृत्वं वर्तते एतदुक्तं वर्तते अतः सृष्ट्यादि अष्टकर्तृत्वं ब्रह्मणः लक्षणं न केवलं सृष्टिस्थिति लयकर्तृत्वं ब्रह्मणः लक्षणम् एतदत्र न उक्तं किल वरुणेन न उक्तं ये न जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति इति उक्तम् अष्टकर्तृत्वं नोक्तम् इति चेत् तथा न
अष्टकर्तृत्वम् उक्तम्। यत् प्रयन्ति इति लयः प्रतिपादितः तावदेव नास्ति, अभिसंविशन्ति इति शब्दः वर्तते। विशन्ति इत्यस्य प्रवेशः इत्यर्थः, संविशन्ति इत्यस्य समीचीनप्रवेशः। अभिसंविशन्ति इति उपसर्गद्वयं तत्र प्रक्षिप्य अभिसंविशनं नाम भगवान् मोक्षप्रदाता इत्यर्थः। एवं चेत् सः मोक्षं प्रददाति इत्यर्थः। इदानीं मोक्षः वर्तते वा? न। इदानीं कः वर्तते? बन्धः वर्तते। एवञ्च एतादृशबन्धप्रदत्वं तस्यैव। बन्धः कुतः जातः अस्माकम्? अज्ञानेन। अज्ञानेन बन्धः जातः। एवं चेत् इदानीम् अस्माकम् अज्ञानमपि स एव दत्तवान्। अनन्तरम् अतः तस्मादेव बन्धः समुत्पन्नः। मोक्षं प्रददाति किल? कथं मोक्षं प्रददाति? ज्ञानेन। एवञ्च बन्धं नाशयितुं ज्ञानं प्रयच्छति। एवं चेत् जीवस्य अज्ञानं ददाति, संसारं बन्धं ददाति, ज्ञानं ददाति, मोक्षं ददाति इत्यस्य अर्थकरः नियमनं करोति इत्यर्थः। एवञ्च अभिसंविशन्ति इति एक एव शब्दः वर्तते, परम् अभिसंविशनम् इति प्रयोगात् सृष्टिः, स्थितिः, लयः, नियमनं, ज्ञानम्, अज्ञानं, बन्ध, मोक्ष इति अष्टकर्तृत्वं भगवतः उच्यते इति अत्रापि भाष्ये किमुच्यते? एवम् उत्तरत्र वर्णः स्वपुत्रं प्रति उपदिदेश एतज्जीवस्य सम्भवति वा इति पृच्छन्ति अत्र इदानीम्। अतः तत्र ब्रह्मशब्दस्य तदेव उच्यते, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रविशन्ति तद्ब्रह्म तद्विजिज्ञासस्व इति तैत्तरीयोपनिषदि स्पष्टतया अयमेव उपास्यः तदेव ब्रह्म इति स्पष्टमुक्तम्। इह संशयः जिज्ञास्यं ब्रह्म जीवः सर्वेश्वरो वा इति। अत्र जीवः उत सर्वेश्वरो वा इति संशयः। विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति तत्रैव जीवेपि ब्रह्मत्वध्येयत्वादि श्रवणात् अदृष्टद्वारा भूतोत्पत्त्यादि हेतुत्व संभवाच्च जीव स्यात् इति प्राप्ते जिज्ञास्यस्य ब्रह्मणः लक्षणमाह जन्माद्यस्य यतः इति पीठिका प्रदत्ता। एतत् ज्ञातं वा इदानीं? भृगुर्वैवावृणिः इति उक्त्वा अत्र संशयः विषयो विषयश्चैव पूर्वपक्षस्ततोत्तरम् अधिकरणं चेति पंचांगम आहुरधिकरणं बुधाः इति वर्तते। अतः अत्र विषयवाक्यं वर्तते। संशयः अत्र वर्तते। किम् इति संशयः वर्तते? अत्र जिज्ञास्यं ब्रह्म जीवः सर्वेश्वरो वा इति। तत्र कारणं किं? संशयं प्रति कारणं किम् इति चेत् विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते इति वर्तते। शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति तत्रैव जीवेपि ब्रह्मत्वं ध्येयत्वम् इत्यादिकं जीवेपि श्रूयते। जीवेपि ब्रह्मत्वमुक्तम् अत्र। तत्रैव ध्येयत्वमपि उक्तं, स एव ध्येयः इत्यपि उक्तम्। एवञ्च श्रवणात् भूतोत्पत्त्यादिकं कथं क्रियते जीवः? यतो वा इमानि भूतानि जातानि येन जातानि जीवन्ति यत्प्रयं तत् उक्तं किल? तत्कथं संगच्छते जीवे? जीवः जगत्सृष्ट्यादिकं नैव करोति किल? जगति अयमपि अन्तर्भूतो वर्तते। एवञ्च तत्सृष्ट्यादिकं कथं कर्तुं शक्यते चेत् जीवः
ಅದೃಷ್ಟದ್ವಾरा स्वयं न अदृष्टद्वारा अदृष्टं नाम पुण्यं पुण्यद्वारा भूतोत्पत्त्यादि कारणं भवति जीवः इति जीवः एव अत्र जिज्ञास्यः इति पूर्वपक्षस्य अवसरः वर्तते तदर्थं सूत्रम् आह जन्माद्यस्य यतः इति पूर्वपक्षाणाम् अयम् आशयः अत्र विज्ञानं ब्रह्म चेद्वेद अर्थात यदि जीवः ब्रह्म विवेकपूर्णः काचिद् व्यक्तिः यदि एतत् जानाति जीवः प्रकृत्या भिन्नः वर्तते सः मतिभ्रष्टः यदि न भवति तर्हि एतद् ज्ञानानन्तरं समस्त शरीरे यत् पापं वर्तते तत् पापं हित्वा सः परमविशुद्धः भवति अनन्तरं सर्वं यत् काम्यफलं वर्तते तत्सर्वं काम्यफलं सः भुङ्क्ते अतः जीवः एव ब्रह्म इति ब्रह्मशब्दवाच्यः जीवः एव इति अत्र पूर्वपक्षः कृतः आत्मावारे श्रोतव्यः मन्तव्यः निदिध्यासितव्यः इति विषयवाक्तम् उक्तं किल अस्माभिः इत्यत्र आत्मावारे श्रोतव्यः इति श्रुतिद्वारा जीवं प्रत्येव ब्रह्मत्वम् उक्तम् आत्मावारे श्रोतव्यः मन्तव्यः निदिध्यासितव्यः किं प्रति उक्तम् आत्मा इति शब्दः जीवपर्यायः आत्मावारे श्रोतव्यः जीवः एव श्रोतव्यः जीवः एव मन्तव्यः स एव निदिध्यासितव्यः इति जीवं स्वीकृत्य एव उपास्यत्वादिकं तत्र वर्णितं वर्तते आत्मशब्दस्य जीवः इत्यर्थः इति पूर्वपक्षः माधवमते आत्मवारे वर्तते माधवमते ಇಲ್ಲ अत्रैव अत्र विज्ञानं ब्रह्म चेत् तस्माच्चिन्न प्रमाद्यते तत्सर्वम् उक्तं टीकायां तदपि उक्तम् टीकायाम् आत्मवारे टीका इति वर्तते किल शरीरे विद्यमानं विज्ञानं जीवरूपं ब्रह्म चेद्वेद प्रकृतितः विविच्य यदि जानाति तर्हि पाप्मनो हित्वा निर्वद्य सन् सर्वान् कामान् प्राप्नोति कृतकृत्यो भवति इति ब्रह्मणः लक्षणम् एवञ्च असाधारणधर्म वचनम् इतरभेदानुमापकं वा लक्षणं भवति उपलब्धं वा तत्र वर्तते
एतत् ज्ञातं किल? अत्र अनन्तरम् असाधारणधर्मवचनम् इतरभेदानुमापकं वा टीकायां टीकायां टीकायाम् अवतरणिका भाष्य टीकायां जन्माधिकरणे अवतरणिका भाष्यं वर्तते 62 विज्ञानं ब्रह्म चेद्वेद तस्मात् चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इत्यत्र जीवेपि ब्रह्मत्वं ध्येयत्वम् इत्यादि श्रवणात् अदृष्टद्वारा भूतोत्पत्त्यादि हेतुत्व संभवाच्च जीवस्यात् इति प्राप्ते जिज्ञास्यस्य ब्रह्मणः लक्षणमाह इति एतत् भाष्यम् एतद् भाष्यम् अनन्तरम् अत्र टीका वर्तते भवतां तत्र किञ्चित् व्यत्यासः वर्तते हाँ समीचीनं करेक्ट् किम् ನಾನು पूर्वत्र इति यो वै भूमा इत्यत्र भूमशब्देन आत्मा वा द्रष्टव्यश्रो तत्र उक्तं किल आत्मा वा रे द्रष्टव्यश्रोतव्यो मन्तव्यः इति उक्तं किल तत्र तत्र आत्मशब्देन जीवम् अभिप्रेत्य सूत्रकारेण ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्देनापि तं जीवमेव आह अतः भूमादिवाक्यात् प्राक् पत्यादि प्रियतमा प्रियता पत्यादि प्रियता संसूचनाय तत्र तत्र जीवस्यैव बोध्यत्वात् अतः ब्रह्मशब्दस्य जीवे रूढत्वादपि तथा इत्याह बृहत् इति बृहज्जाति जीवकमलासन शब्दराशिषु इति कोशः वर्तते कोशेपि ब्रह्मशब्दस्य जीवे प्रयोगः दृश्यते एवञ्च रूढिरपि वर्तते एवञ्च रूढिरपि वर्तते अथ ब्रह्मशब्दस्यैव जीवे रूढत्वादपि तथा इत्याह बृहत् इति तदेव उक्तं तत्र यतो वा इति यतः प्रकृतिजीवशक्तिकात् ब्रह्मणः हेतोः यतो वा इत्यस्य यतः इत्यस्य अर्थः कः प्रकृतिजीवशक्तिकात् ब्रह्मणः हेतोः भूतानि जायन्ते इति अर्थः करणीयः सोऽपि अर्थः तत्र येन जातानि जीवन्ति यत्प्रयन्त्यभिधं विशन्ति तद्विजिज्ञासस्व इति आमेಲೆ शरीरे पाप्मनो हित्वा इत्यादिकम् उक्तं तदपि व्याख्यातं तदनन्तरं किं वर्तते सन् सर्वान् कामान् अश्नुते प्राप्नोति कृतकृत्यो भवति इत्यर्थः ज्ञातं वा तदुपलब्धं वा अनन्तरं वर्तते ब्रह्मणो लक्षणम् एतत् सर्वं ब्रह्मणः जीवस्य लक्षणं भवितुमर्हति इति उक्तम् असाधारणधर्मवचनम् इतरभेदानुमापकं वा लक्षणम् उपलब्धं वा इतरभेद अनुमापकं वा मापकं वा लक्षणम् एतत् ज्ञातं वा तत् किम् ब्रह्मणलक्षणमिति असाधारणधर्मम् अस्य अस्य अयमर्थः किमिति चेत् इदानीं ब्रह्मणः लक्षणम् उक्तं किल यतो वा इमानि भूतानि जायन्ते इति तत् कस्य लक्षणम् अथवा जीवस्य वा लक्षणं भवितुम् अर्हति इति पूर्वपक्षः क्रियते लक्षणं कुतः वक्तव्यम्
इदानीम् अथातो ब्रह्मजिज्ञासा इति उक्तम्। अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्दस्य जीवः इत्यर्थः। अतः जीवस्य जिज्ञासा करणीया इति पूर्वपक्षः। अतः किमुच्यते? जन्माद्यस्य यतः इति लक्षणम् उच्यते ब्रह्मणः। इदानीं कथं विचारयितुं शक्यते? ब्रह्मणः जिज्ञासा कर्तव्या इत्यत्र ब्रह्मशब्दस्य यदि विष्णुः इत्यर्थः भवेत् नाम विष्णोः जिज्ञासा करणीया। करणीया नाम कथं? सः कः? विष्णुः कः इति यदि न ज्ञायते कथं वा विचारं कर्तुं शक्यते? अथवा यदि ब्रह्मशब्दस्य जीवः इति अर्थः भवति तदानीमपि जीवजिज्ञासा करणीया इत्यर्थः स्यात्। जीवो नाम कः इति चेत् तदानीं लक्षणं वक्तव्यं भवति। किं लक्षणम् उक्तं? यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिधं विशन्ति इति जगज्जन्मादिकर्तृत्वं ब्रह्मणः लक्षणम् अथवा जीवस्य लक्षणम् इति पूर्वपक्षः। एतद् लक्षणं कुतः उच्यते इति चेत् गोः सास्नादिमत्वं लक्षणम्। सास्नादिमत्वं लक्षणं कुतः उच्यते इति चेत् गौः नाम का इति ज्ञानम् आवश्यकं किल अस्माकं। कश्चित् पुरुषः मां प्रति आगत्य पृष्टवान् किमिति, ए गौः नाम का? अहम् उक्तवान् सास्नादिमान् गौः, सास्नादिमत्वं गोर्लक्षणम्। यत्र सास्नादिमत्वम् उपलभ्यते तस्य तर्हि इयङ्गौः इति व्यवहारं कर्तुं सः प्रभवति। अतः लक्षणं नाम असाधारणधर्मवचनं तदेव सास्नादिमत्वम्। एकं कारणं लक्षणं प्रति असाधारणधर्मवचनं लक्षणं कुतः उच्यते? असाधारणधर्मः एव लक्षणं कुतः उच्यते? व्यवहारार्थम्। अन्यत् कारणं किं? व्यावृत्त्यर्थम्। व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् इति लिखितम्। व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम्। यस्य कस्यापि लक्षणं कुतः उच्यते? व्यावृत्तिः इतरभेदजनकत्वं व्यवहारः इति लक्षणस्य इतरभेदजनकत्वं व्यवहारः इति लक्षणकथनस्य प्रयोजनद्वयं वर्तते। सास्नादिमत्वं गोर्लक्षणम् इति यदा उच्यते तदानीम् अन्यत्र सर्वत्रापि अत्र सास्ना वर्तते अतः इयङ्गौः इति व्यवहारं कर्तुं शक्नोति। एकं प्रयोजनम्। अन्यत् प्रयोजनं महिषं दृष्ट्वा इयं गौः न रासवं पश्यति डांकी तत्र अत्र सास्नादिमत्वं नास्ति अतः इयं गौः न इति गवी इयं गौः रासवेन भिन्ना महिष भिन्ना इति ज्ञानार्थञ्च लक्षणम् आवश्यकं भवति। एवञ्च प्रयोजनद्वयं व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनं तदेव अत्र उक्तम्। असाधारणधर्मवचनम् इति लक्षणम् इति वक्तव्यं। तत्र वचनम् इतरभेद अनुमापकं वा लक्षणम्। इतरभेदम् अनुमापयति अतः तद्लक्षणं भवति। न च जगज्जन्मादिकर्तृत्वम् एतज्जीवे सम्भवति तस्य तत्र असामर्थ्यात् इति निरूपयीति इतरव्यपदेशात् इत्यादिना अत एव जीवाद् भेदश्च अनुमीयते इति तदेव उच्यते।
जगज्जन्मादिकर्तृत्वम् इति लक्षणम् उच्यते तर्हि जगज्जन्मादिकर्तृत्वं जीवस्य कदापि न संभवति इति उच्यते। जगज्जन्मादिकर्तृत्वं कथं ज्ञातुं शक्यते जीवस्य? किमपि कर्तृत्वमेव नास्ति तस्य, किञ्चित् किञ्चित् कर्तृत्वं वर्तते, एकस्य गृहस्य कर्तृत्वमपि नास्ति। एवं चेत् जगज्जन्मादिकर्तृत्वं कथं जीवे एतद् जीवे न संभवति, तस्य तत्र असामर्थ्यात् सामर्थ्यं नास्ति इति निरूपयति, उत्तरत्र निरूपणं करोति। इतरव्यपदेशात् इत्यादिना ओम इतरव्यपदेशात् इति उत्तरत्र सूत्रं भवति, तत्रापि एतदेव उच्यते। इत्यादिना अतएव जीवात् भेदश्च अनुमीयते। अतः एव जीवः ब्रह्मणः सकाशात् भिन्नः। कुतः? ब्रह्मणि जगज्जन्मादिकर्तृत्वं वर्तते, जीवे जगज्जन्मादिकर्तृत्वं नास्ति। अतः इदं ब्रह्म जीवात् भिन्नम् इति भेदश्च ज्ञायते, ब्रह्मणः लक्षणमपि ज्ञायते इति अत्र उक्तम्। इतरव्यपदेशात् इति सूत्रमेव उत्तरत्र आगच्छति। द्वितीयं सूत्रं किं? जन्माद्यस्येतः इति द्वितीयं सूत्रं। यतः जन्मादि अस्य जन्मादि तत् ब्रह्म इति समन्वयः तत्र। यतः यतः इत्यस्य परमेश्वरेण इत्यर्थः, अर्थात् अचिन्त्य शक्तिसम्पन्नः यः भगवान् श्रीकृष्णः परमेश्वरः वर्तते, स एव स्वयं विश्वस्य कर्ता, पालकः, अनुग्राहकः, पोषकः, विनाशकः। एवं अस्य प्रपञ्चस्य उपादानकारणम् अस्य परिदृश्यमानस्य चतुर्दश भुवनात्मकस्य प्रपञ्चस्य जन्मादि उत्पत्तिस्थितिलय इत्येवमादि ब्रह्मणि वर्तते। अतः तदेव ब्रह्म। अत्र नास्ति एतत्, अहं वदामि तावदेव। अत्र वाक्यं नास्ति। समीचीनं। घण्टा कति अभवत्? 12? 5 minutes. Okay. समीचीनम्, अत्यन्तं समीचीनम्। समीचीनं। विषय बाहुल्यं वर्तते, बहु विषयाः वर्तन्ते।